केशवाय नमः। नारायणाय नमः, माधवाय नमः, गोविन्दाय नमः। पुनराचम्य केशवाय नमः, नारायणाय नमः, माधवाय नमः, गोविन्दाय नमः, विष्णवे नमः, सुन्दराय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, निरुद्धाय नमः, पुरुषोत्तमाय नमः, दक्षाय नमः, नरसिंहाय नमः, अच्युताय नमः, धनाधराय नमः, उपेन्द्राय नमः, हरे नमः, श्रीकृष्णपरमात्मने नमः। प्राणायामः। प्रणवस्य परब्रह्म ऋषि परमात्मा देवता देवी गायत्री छन्दः प्राणायामे विनियोगः। आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरो श्रीमन्महा गणाधिपतये नमः। इष्टकुलदेवता इष्टकुलदेवता प्रीत्यर्थम् आदौ ताम्बूलप्रदानं करिष्ये। सर्वेषां यजमानानां कुलस्वामिकुलदेवताभ्यो नमः। एतत् भोगिबलं ताम्बूलं व्यवहारकद्रव्यरक्षणां समर्पयामि। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रवृत्ते भद्रायै नयदा प्रणदास्मदा मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भवे शर्वाय महादेवाय ते नमः। यजमानानां कुलस्वामिकुलदेवता आसीमान्तमस्तकरापरिवरा पूर्वस्थितग्रामदेवताभ्यो नमः। गर्भेदां सकलोपराराज नमस्करोमि। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। कृतेन पूजनेन तत्तद्देवताश्च प्रीयन्ताम्। श्रीमन्महामङ्गलमूर्तये नमः। इष्टदेवताभ्यो नमः, कुलदेवताभ्यो नमः, ग्रामदेवताभ्यो नमः, स्थानदेवताभ्यो नमः, वास्तुदेवताभ्यो नमः, एतत्कर्मप्रधानदेवताभ्यो नमः, आदित्यादिपग्रहदेवताभ्यो नमः, सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। अभिगरवस्तु सुमुखश्चैकदन्तश्च धूम्रकेतुगुणाध्यक्षो बालचन्द्रोपगानः नामानि यपणे शृणुयादपि आरम्भे विवाहेन प्रवेरे निर्गमेन शुक्लाम्बरधरं देवं शुजवर्णं चन्द्रपदं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायण नमोस्तुते। सर्वकार्येषु नासते दाममङ्गलं येनामृतस्थो भगवान् मङ्गलाय तनं हरेः। देवनगनं सुजनं देव दानाबलं चन्द्रबलं देव विद्याबलं दैवबलं देव लक्ष्मीबले देवं करामि यापस्तेषां निरस्तेषां कुतस्तेषां परालयः येषां निरस्यामोर्धेस्तो जनार्दनः। विनायकं ब्रह्माणं ब्रह्मविष्णुमहेन्द्रान् सरस्वतीं प्रणम्यादौ सर्वकार्यासिद्धये अभीप्सितासिद्ध्यर्थं पूजयो यत्राग्रैः द्रव्यविकरारतस्मै गणाधिपतये नमः। परमेश्वरं कालेषु भुवेश्वराः देवाचन्द्रसिद्धिं ब्रह्मेशारदाः श्रीमद्भगवतो महाप्रजते विष्णुराध्या प्रमाणस्य ब्रह्मणादि परार्धे विष्णुबले श्री श्रीवाराह स्मरमन्त्रे कलियुगे वितरणे भारतवर्षे भारतखण्डे जाम्बुद्वीपे दण्डकारण्ये देशे गुरावर्याः रक्षणे भाग्यशाले बालके अस्मिन् व्रतवारे व्यवहारके क्रोधी नाम संवत्सरस्य उदगयने वसन्तऋतौ चैत्रमासे शुक्लपक्षे अद्य प्रतिपद्यान्ध्रौ अद्य वासरः सोमवासरे नक्षत्रम् अश्विनी नक्षत्रे मेषस्वरे वर्पाले चन्द्रे विष्णुयोगे विष्णुकरणे मेषस्वरे श्री सूर्ये मेषस्वरे देवराजगुरौ शैलेरुग्रहेषु राशिस्थानानि सितेषु तत्सु शुभरामनवकरण एवं गुणविशेषायां शुभपुण्यतिथौ मम आत्मनः श्रुतिस्मृतिपुराणोक्तपुण्यफलप्राप्त्यर्थं श्रीपरमेश्वरप्रीत्यर्थः शुभभूतिपन्नः पराशरभा अहं कौण्डिन्यगोत्रोत्पन्नस्य मुरलीकृष्णशर्मणः यजमानस्य शाण्डिल्यगोत्रोत्पन्नस्य अमितकुमारशर्मणः यजमानस्य शाण्डिल्यगोत्रोत्पन्नः शोभनाविश्वासनाम्न्याः यजमानायाः रघुगणगोत्रोत्पन्नस्य अनेकेशवरासपुत्र मङ्गलगोत्रोत्पन्नस्य प्रदीप्तगुप्ताशर्मणः यजमानस्य मङ्गलगोत्रोत्पन्नस्य कृत्तिका दास्याः यजमानायाः मङ्गलगोत्रोत्पन्नायाः विधिगुप्ता यजमानायाः मङ्गलगोत्रोत्पन्नस्य मानवगुप्ताशर्मणः यजमानस्य वसिष्ठगोत्रोत्पन्नस्य शङ्करप्रसादभट्टाचार्य यजमानस्य वसिष्ठगोत्रोत्पन्नस्य पत्न्यायाः श्रीमती कोयलभट्टाचार्यनाम्न्याः यजमानायाः वसिष्ठगोत्रोत्पन्नस्य देवदत्तभट्टाचार्य यजमानस्य रेणुका वृषभराशि मृगशिरा नक्षत्रस्य GS किरणकुमारशर्मणः यजमानस्य काश्यपगोत्रोत्पन्नस्य सञ्जीवकैतवमलयजमानस्य काश्यपगोत्रोत्पन्नायाः श्रीमती ज्योतिसाहनी यजमानायाः काश्यपगोत्रोत्पन्नस्य उत्तमप्रसाद केसरवाणी शर्मणः यजमानस्य नागवल्लीगोत्रोत्पन्नस्य गोपी कोटावल्ली यजमानस्य नागवल्लीगोत्रोत्पन्नायाः प्राधान्या कोटावल्ली यजमानायाः मौद्गलोत्रोत्पन्नायाः पाकलाकामीशुलयजमानायाः मौद्गलगोत्रोत्पन्नायाः रुक्मिणी मितावल्लीयजमानायाः मौद्गलगोत्रोत्पन्नस्य पाकला साई कामेश्वरयजमानस्य मौद्गलगोत्रोत्पन्नस्य पाकला षट्कामेश्वरयजमानस्य मौद्गलगोत्रोत्पन्नस्य पाकला सत्यनारायणमूर्तियजमानस्य मौद्गलगोत्रोत्पन्नस्य पाकला लक्ष्मीयजमानायाः शाण्डिल्यगोत्रोत्पन्नस्य शैलेन्द्रकुमारत्रिपाठीयजमानस्य वसिष्ठगोत्रोत्पन्नस्य रामकृष्णभजङ्गरावपाण्डेयजमानस्य वसिष्ठगोत्रोत्पन्नस्य विमलरामकृष्णपाण्डेयजमानस्य वसिष्ठगोत्रोत्पन्नस्य प्रमोदरामकृष्णरावपाण्डेयजमानस्य। वसिष्ठगोत्रोत्पन्नायाः सोनाली प्रमोदपाण्डेयमानायाः वसिष्ठगोत्रोत्पन्नायाः ऐश्वर्या प्रमोदपाण्डेयमानायाः वसिष्ठगोत्रोत्पन्नायाः उत्पन्नस्य राहुल प्रमोदपाण्डेयमानस्य शाण्डिल्यगोत्रोत्पन्नस्य शुभ उपाध्याय श्रवणः यजमानस्य काश्यपगोत्रोत्पन्नस्य मोहितचतुर्वेदी श्रवणः यजमानस्य एतेषां गोत्रोत्पन्नः सर्वेषां यजमानानां प्रतिनिधिभूतः अहं यजमानानां सर्वेषां सकलकुटुम्बानां सकलपरिवाराणां क्षेमस्थैर्य आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं शान्त्यर्थं पुष्ट्यर्थं तुष्ट्यर्थं समस्तमङ्गलावाप्त्यर्थं समस्ताभ्युदयार्थं च राजदेविकादिभौतिकाध्यात्मिकोत्तरविधोत्पादकपदार्थं धर्मार्थकाममोक्षचतुर्विधपुरुषार्थं भक्तिज्ञानवैराग्यसिद्ध्यर्थं विशेषतः सर्वेषां यजमानानां प्रचलितसेवा व्यवसाये च स्वेदप्राप्त्यर्थं तद्वारा प्रभूतधनधान्यसमृद्ध्यर्थं मनोवाञ्छित सकलमङ्गलकामना सिद्ध्यर्थं सकल अरिष्टदूरीकरणद्वारा सकलाभीष्टकामना सिद्ध्यर्थं श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणे त्रिगुणात्मिका शक्ति महालक्ष्मी देव्याः अखण्डकृपा प्रचार प्राप्त्यर्थम् आदित्यादिग्रहण अनुकूलतालाभार्थम् अद्य शुभेन्नी सग्रहमख लक्ष्मी यागाख्यङ्गरमकरिष्ये तत्रादोदनविनतां महागणपति पूजनं स्वस्ति पुण्याहवाचनं मातृका स्मरणं नान्दी स्मरणं च करिष्ये। ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमां ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदाः शृण्वन् अस्यां मुहूर्तौ महागणपतिं साङ्गं सपरिवारं कायनं जगद्दिकम् आवाहयामि स्थापयामि। महागणपतये नमः ध्यायामि। महागणपतये नमः। आसनार्थे अक्षरान् समर्पयामि। महागणपतये नमः। लेपनार्थे चन्दनं समर्पयामि। महागणपतये नमः। सर्वालङ्कारार्थे अक्षरान् समर्पयामि। महागणपतये नमः। सिद्धिभ्यां नमः। हरिताकुङ्कुमं सकलसौभाग्यद्रव्यं समर्पयामि। महागणपतये नमः। सर्वालङ्कारार्थे अक्षरान् समर्पयामि। महागणपतये नमः। कालोद्भवं पुष्पाणि समर्पयामि। महागणपतये नमः। स्थापितधूपं समर्पयामि। महागणपतये नमः। स्थापितदीपं समर्पयामि। महागणपतये नमः। नैवेद्यार्थे गुडखाद्यनैवेद्यं निवेदयामि। अमृताय राम प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा नैवेद्यं समर्पयामि। तदं नैवेद्यं प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा। उत्तराभोजनं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करोद्बलपदार्थे सुपुष्पचन्दनं समर्पयामि। मुखवासार्थे मुखीबलं ताम्बूलानमहानकद्रव्यलक्षणां समर्पयामि। फलार्थे कल्पितनारीकेन महाफलं समर्पयामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। महागणपते नमः। कार्तिकेयनीराजनदीपां समर्पयामि। ॐ निषदे गणपते गणेशत्वाबाहुर्विप्रलवङ्गवीरां हृदे चक्रीयरे किञ्जाले महामनकं महागणपते नमः। मन्त्राक्षरान् समर्पयामि। नमस्करोमि। प्रार्थना विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाश्रितविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। वक्रतुण्ड महाकाय सूर्यकोटि निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। महागणपते नमः। प्रार्थनां नमस्कारान् समर्पयामि। अनया विघ्नेश्वरपूरया सकलविघ्नहर्ता शुभफलदाता महागणपतिः प्रीयताम्। ॐ मही द्यौः पृथिवी च नैव यज्ञमिवक्षरां बिभृतां नो प्रेमभिः। ॐ ओषधयः संवरन्ते सोमेर्धराज्ञास्मै करोति ब्राह्मणसकलानिर्मारयामसि। आरिगर्गरजं मयिरदारापै वैस्वत्यात्वा विशन्त्विन्दो समुद्रमिव सिन्धवस्सामा सहस्रमापद प्रजया पुष्पस विशराग्रैः। ॐ एवं मे गङ्गे यमुने सरस्वती दृष्टोमगसुजलापृष्णया अस्य क्रियामृतदेवतस्तया ऋषिकेशुनय्या च लोमया कारान्तरादर्शानद्दुष्टाङ्गरेषणीम् ईश्वरेका सर्वभूतानान्ताभ्योपवेश्वर्याम् ॐ काण्डात् काण्डात् रोहन्ते परिरपुरुषपरे एवानुदुर्वे प्रथमसहस्रेण श्रेणदा ॐ या फलनीर्या फला पुष्पाया च पुष्पणेः प्रचोरास्तानो मुञ्चन्वगहः अध्यस्तमूर्तमूर्तं प्रजासो दत्समरन्दरतो निराय हरिप्रयच्छन्द्रचन्द्रयां हव्यान् विश्वदेव्यारा स्वरत्नादराश्रयः प्रापरिवेदागासोश्रयान्वराजमानः स्वादयोवनदारे वयन्तः ॐ पूर्णादरविपरावृतपूर्णापदरापदा वत्सविक्रीणावहायुषमूर्जकोशलकृतो अस्तेनमानो हविर्वहे अहेणमानो वरुणे बोद्धर्षकसमानाय प्रमोषैः अस्मदुत्तरकलशे पश्चात् दक्षिणकलशे वरुणं साङ्गं सपरिवारं सायलं रग्गम् आवाहयामि। भावयामि ध्यायामि वरुणाय नमः। ते आसनार्थे अक्षरां समर्पयामि वरुणाय नमः। विलेपनार्थे चन्दनं समर्पयामि वरुणाय नमः। ते अक्षरान् समर्पयामि वारुण्यै नमः। समेच्यै नमः। हरिद्राकुङ्कुमं सकलसौभाग्यद्रव्यं समर्पयामि। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया रतानि पूजार्थं पुष्पाणि प्रतिगृह्यता। मकुलचम्पकपाटलाब्जैः पुन्नागजालकरवीरसालपुष्पैः बिल्वप्रवालतुलसीदलमालदेभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। समर्पयामि महाय नमः। समर्पयामि वरुणाय नमः। वरुणाय नमः। नैवेद्यार्थे प्रतिष्ठापितः। ॐ प्राणाय स्वाहा मकानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा उपानाय स्वाहा ब्रह्मणे स्वाहा। नैवेद्ये पानीयं समर्पयामि। प्राणाय स्वाहा उपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा। उत्तराभोजनं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। ते चन्दनं समर्पयामि वरुणाय नमः। समर्पयामि फलार्थे समर्पयामि अधगर्भरार्तिक्य महानीराञ्जनदीपम्। कर्पूरपूरेण मनोहरेण सुवर्णपात्रोदसंस्कृतेन प्रदीप्तवासा सह सङ्गतेन नीराजनन्देन गतेषु कुर्वे नमः। आञ्जनदीपं समर्पयामि। ॐ उदत्तमं वरुणपाशमस्मदवानमं विमध्यमग्रश्रदाय अदाभजमानत्य व्रतेनवानागसोतदये स्यामा। द्राक्षरान् समर्पयामि। नमस्करोमि। नमो नमस्ते स्फटिकप्रभाय सुष्मेदहाराय सुमङ्गलाय सुपाशहस्ताय जशासनाय जलादिनाथाय नमो नमस्ते। पारपाणे नमस्तुभ्यं वदने देवनायक पुण्याः यावत्तावत्त्वं सुतरो भव सुप्रसन्नो वरदो भव। अपाम्बदिवर्णो प्रीयेता। देवादृणादुराः कुक्षवृताग्राः सर्वे सप्तद्वीपावसुन्दरा ऋग्वेदोथे दुर्वेदसामवेदोषणाः सर्वे करसज्भाषाः शान्तिपुष्टिकृताः यान्तु यजमानायाः शान्तरतन्द्रुतक्षेकारकाः सर्वे समुद्रादर्तस्लीप्ताः आयान्तु यजमानानां उत्तरकरवेक्षरांशुभेद मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव सर्वेभ्यो देवेभ्यो नमः। ब्राह्मणेभ्यो नमो नमः। दक्षिणेन पाणिना स्वर्णपूर्णकरसन्धारयित्वा आजरः प्रार्थयते प्रार्थनामाह एताः सत्या आचराः सन्तु। दीर्घानागानद्योगरयश्रेणविष्णुराजतेनाय प्रमाणेन पुण्याहं दीर्घमायुरस्वरिभवन्तो ब्रुवन्तो तेनाय प्रमाणेन दीर्घमायुरस्तु। दीर्घानागानद्योगरयश्रेणविष्णुराजतेनाय प्रमाणेन पुण्याहं दीर्घमायुरस्वरिभवन्तो ब्रुवन्तो तेनाय प्रमाणेन पुण्याहं दीर्घमायुरस्तु। द्योगरयश्रेणविष्णुराजतेनाय प्रमाणेन पुण्याहं दीर्घमायुरस्वरिभवन्तो ब्रुवन्तो तेनाय प्रमाणेन पुण्याहं दीर्घमायुरस्तु। पात्रमध्ये शिवा आपसन्तो सन्तु शिवा आपः हरितो मनीयं गन्धाः पान्दो सौमङ्गल्यं चास्तोऽक्षराः पान्दो आयुष्मस्तो पुष्पं पान्दो सौश्रेयमस्तो ताम्बूलान् पान्दो ऐश्वर्यमस्तो दक्षिणा पान्दो दीर्घमायुश्रेयश्चां ते पुष्टिस्तुष्टिश्चास्तु। यं कृत्वा सर्ववेदयज्ञक्रियाकरणकर्मारम्भा शिवाशोभना प्रवर्तन्ते तमहमोङ्कारमादिं कृत्वा जज्ञसामाशीर्वचनं ज्ञानं भवद्निराधः पुण्यं पुण्याहं वाजयिष्ये वाच्यता। निर्माणानां प्रतिनिधिभूतः अहं श्रीवत्सगोत्रोत्पन्नम् ओङ्कारभट्टशर्माणं ब्राह्मणम् अस्मिन् लक्ष्मीयाकर्मणि आचार्यं कर्म करिष्यामि। नमो सुरन्ताय सहस्रमूर्तये सहस्रवात्मं मम यज्ञेऽस्मिन् आचार्यो भवप्रतास्य भवन्तो प्रजरा मया सत्तन्ने कर्तव्यं कर्तव्यं निराध्यायेन अन्योन्यसहायेन कर्म करिष्यामि। कर्म करुध्वं वयं क्रमः देवगणास्त्रवे पूजापादाय पादवे मिष्टकामं आवाहदेवरानां मित्रदयामि मित्रदयेत करुणा नमः माधवाय नमः गोविन्दाय नमः केशवाय नमः। नारायणाय नमः, माधवाय नमः, गोविन्दाय नमः, कृष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, ललिताय नमः, पुरुषोत्तमाय नमः, दोक्षराय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, श्रीकृष्णपरमात्मने नमः। प्राणायामः। आपोज्योतिर् समृतं ब्रह्मभूर्भुवस्सुरों वरदमूर्ति श्रीमन्महागणाधिपतये नमः। योगचरणदेव सर्वविष्णुमहेन्द्रदादिपूर्वक्षर्गवर्धमाने श्रीपरमेश्वरप्रेत्यर्थां स्थापनं पूजनम् आदित्यानमग्रहरेवरां स्थापनं पूजनं च स्वातन्त्र्येण करिष्ये। ॐ गणानान्त्वा गणपतिगो वामहे कविन्दवीनामुपमश्रवतमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पर आनुषणबन्धोर्विस्तेरजादनां महागणपते नमः। निर्विघ्नं गुरु ॐ इदं विष्णुर्विक्रमे त्रेदानन्ददैवलं सम्पूर्णमस्य पागसुरे विष्णवे नमः। जलत्रसंसदं भूतं तारमाश्रित्य सर्वदा शान्तिकर्म यज्ञकर्म समारभे। ॐ महेद्यौ पृथुवेशनैमं यज्ञमिवक्षरां विवृतान्नोभरेमभिः। ॐ ओषधये सम्परन्ते सोमे रुद्रराज्ञास्मै करोति ब्राह्मणतकराजन् पारयामसे। ॐ आजगरकरशं मयूर्धारापयस्वत्यात्मा विषन्त्वन्दवसमुद्रमेवसन्दवस्सामा सहस्र आभज प्रजया पशुभिः सह पुनर्मांसरात्रैः। ॐ यमं मे गङ्गे यमने सरस्वती असिग्नया मरुदे वरस्तयार्जैकैयेषणय्या शरोमया। ॐ ॐ अश्वत्थैवो निसुन्दं पर्णैवो वसते कृता गोपालैक्यरातरयत्तनवरपूरुषा। ॐ या फलनीर्या अफला पुष्पाया पुष्पणेः परस्परिप्रचोदास्तानो वञ्चन्वगहः। ॐ अग्नेरेतश्चन्द्रगिरण्यम् अध्यस्तम्भूतमृतं प्रजातो तत्सम्परन्नतरणोदराय अधिप्रयश्चन्द्रचन्द्रयाम्। ॐ बृहस्पते ऋषद्वनो हव्यान् विश्वदेव्यारास्मृत्नाराशुरेः। ॐ युवासमादापरिवेदागासुश्रेयान् भुवनजायमानः। तन्धीरातकवयोन्नयन्ति स्वादयो मनदारे वयन्तः। ॐ पूर्णादरविपरापरदपूर्णापदनापदावत्सविक्रीणावः विषमूर्जकोशरकृतों तत्त्वायामि ब्रह्मणावन्तमानसदाजास्तैर्मानो हविर्भिः अहेणमानो वर्णय बोद्धर्षकलमानाय प्रमोषैः अस्मिन् करशे वर्णं साङ्गं सर्वं आवायामि स्थापयामि। वरुणाय नमः। सर्वोपचारार्थे गन्धाक्षरपुष्पं समर्पयामि। वरुणाय नमः। धूपं समर्पयामि, दीपं समर्पयामि। नैवेद्यार्थे पुरतस्थापितफलहारनैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, वपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा, ब्रह्मणे स्वाहा। नैवेद्यमध्ये पानीयं समर्पयामि। पुनः ॐ प्राणाय स्वाहा, वपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा, ब्रह्मणे स्वाहा। उत्तरापोषणं समर्पयामि, हस्तप्रक्षालनं समर्पयामि, मुखप्रक्षालनं समर्पयामि। करोद्वर्तनार्थे सपुष्पचन्दनं समर्पयामि। मुखवासार्थे पूगीफलताम्बूलं व्यापारकेन्द्रविलक्षणां समर्पयामि। फलार्थे उपकल्पितफलं समर्पयामि। वरुणं बाणहस्तं जारदां परमेश्वरां अस्मिन् कलशे वरुणं वरुणाय नमः। मन्त्राक्षरां समर्पयामि। नमस्करोमि। आवाहनं न जानामि न जानामि पार्थिवं पूजां चैव न जानामि। क्षम्यतां परमेश्वर। महावरुणाय नमः। प्रार्थना नमस्कारान् समर्पयामि। अनेन पुरुषेण अपामनिवरुणः प्रीयतां मुख्यदेवतां। नमो देव्ये महादेव्ये शिवाय सततं नमः। नमः प्रकृते भद्राय नयदा प्रणदा सुता महालक्ष्मी विद्महे भक्तपत्ये च देवे तन्नो लक्ष्मी प्रचोदयात्। अस्मिन् नारीकेन महाबले महालक्ष्मी महालक्ष्मीं साङ्गां सपरिवारां परिवारां साविनां जगत्काम् आवाहयामि। ॐ भूर्भुवः महालक्ष्म्यै नमः। आदित्याचे पण करून घे। ध्यायामि। आदित्याचे करून घे म्हणून तुला बसवलं। ॐ आसत्येन्द्र जावर्तमानो न वेदेन मृतं मृतं च हिरण्येन विदार्देन देवो यारिभुना विपश्यन्न। ॐ भूर्भुवः कलिङ्गदेशोद्भव काश्यपगोत्र सूर्याय गच्छ यरिष्ट सूर्याय सहित सूर्याय नमः। सूर्यम् आवाहयामि। स्थापयामि। ॐ आप्याय सर्वेदरे विशरस्व पुण्यं भवावारिदरङ्गदे। ॐ भूर्भुवः यमनादेनो सोमया गच्छ यरिष्ट श्रू सहित सोमाय नमः। सोमम् आवाहयामि। ॐ अग्निर्मूर्धादिभगवत्पतिः पृथिव्यायम् अपावृतागोचरते। ॐ भूर्भुवः अवन्ते समद्भव ॐ यथाचरेश स्थापयामि। पूजध्वम्। पूर्ते सकसृजेदामयञ्च पुनः प्रणवज्ञस्वा। स्थापयामि ओम बृहस्पते हरियधर्यो अर्हार्जुमद्विभारिकृतमज्जनेषु यद्येत यक्षपदरद प्रजा तस्मात् द्रवणन्दे चित्राम् ओम पूर्वस्वः सिन्धुदेशोद्भव आङ्गिरसगोत्र बृहस्पते आगच्छैरिट्ट आवायामि स्थापयामि ओम शुक्रन्ते अन्यन्ते जदन्ते अन्यन्विशलोपयहनेज्यवनिवासे विश्वानि मायावृतदावो भद्रादे भूषण्यराजरस्तो ओम पूर्वस्वः भोजगणदेशोद्भव भारतगोत्र आगच्छैरिट्ट आवायामि स्थापयामि ओम शन्नो देवीरविष्टया आपो बन्धुवेदये संयोरविद्रवचनः ओम पूर्वस्वः यमप्रजापतैतनैश्वराय नमः शरैश्वरम् आवाहयामि। ओम सदा वृत्सका आगया श्रृष्टया वृता ओम पूर्वस्वा राढना पुरोद्भवो पैठसगोत्रो राहो यागच्छैरिट्ट राहवे नमः राहुम् कालसर्पदैतराहवे नमः राहुम् आवाहयामि। स्थापयामि ओम पदा ओम केतुं गृण्वन्त केतवे पेटो मर्या पेषुदे समशिद्रजायथाः ओम पूर्वस्वः अन्तर्वेदमद्भव केतु केतो यागच्छैरिट्ट ब्रह्मदैतकेतवे नमः केतुम् आवायामि स्थापयामि ओम गणानान्त्वा गणपतिगवामहे कविं येषां ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नो ओम पूर्वस्वः गणपतये नमः गणपतिम् आवायामि स्थापयामि ओम ज्ञानवेद चेतनवामसोमपुराणे यतोदरः नवेदः पुनः चतुर्गाणविश्वानामेव ओम पूर्वस्वः दुर्गायै नमः दुर्गाम् आवायामि स्थापयामि ओम वायो षडकरेणाय स्वपोष्याणामनुवादेतु हनृणोर्ताय अनुवारदा ओम पूर्वस्वः ओम पूर्वस्वः वायवे नमः वायुमावायामि स्थापयामि ओम कृतमावानं पिबरपदां पिबरान्तरक्षसविरसस्वाहा अत्वान्तरिक्षाय ओम पूर्वस्वः आकाशाय नमः आकाशम् आवायामि स्थापयामि ओम या वाङ्कशामलवत्यश्वरा सुतृतावलेतया यज्ञविवक्षरा ओम पूर्वस्वः अश्वभ्या नमः अश्वनौ आवायामि स्थापयामि ओम क्षेत्रस्य पतनामयगहिरेणेव लयामते कामश्वं कोटेश्वादनो मृडादीदृशेः ओम पूर्वस्वः क्षेत्रपालाय नमः क्षेत्रपालम् आवायामि स्थापयामि ओम वासोश्वरे प्रतिदाने यस्मान् त्वामेको नमेको भवानः यत्त्वेमहे प्रतिदन्नो निषं ओम पूर्वस्वः वास्तोश्वरये नमः वास्तोश्वरम् आवायामि स्थापयामि ओम राधामित्रमविदारमित्रहवे हवे दुर्मगशोर्मित्रं त्वेन चक्रं बृहोदमित्रं कष्टुरो भगवान् आत्मनः पूर्वस्वः इन्द्राय नमः इन्द्रम् आवायामि स्थापयामि ओम अग्निमेव ओम यमाय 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 नमः यममावायामि स्थापयामि ओम अन्यमन्मदक्षितादयत्यानमो स्थापयामि ओम पुष्पायामि हरेमानो वर्णया गोत्रकल्यामाय प्रमोषेः वरुणाय नमः वरुणमावायामि स्थापयामि ओम वायो जनकरेणाय वस्तुमोक्षाणाय अनुवारदा ओम पुरुषः वायवे नमः वायुम् आवायामि स्थापयामि ओम सोमोऽभिनः प्रजापतिदोषेमहे ओम पुरुषः सोमाय नमः सोममावायामि स्थापयामि ओम अविद्वादेव सुन्दरीशानं पुरावद्भागमेमहे ओम पुरुषः ईशानाय नमः ईशानम् आवायामि स्थापयामि ओम महेन्द्य प्रवेशनैमयस्य विवक्षरां ओम ओषधयः सोमेन दहराज्ञायस्मै विरोधिप्रामणसकराविस्पारयामसे ओम ओम एवं मे गङ्गे यमुने ओम काण्डात् काण्डात् पुरुष पुरुष प्रिय देवानो दूर्मे प्रधान सहस्रेण शतेन च ओम तत्त्वायामि ब्रह्मणावन्तमानमानो वरुणया गोत्रचतुर्मानाय प्रमोषीः अस्मिन् एकान्यकलशे वरुणं सार्वं च परिवारं सायुधं आवाहनानि पूजनाख्यं कर्म करिष्ये। हरध्यानम् हस्तन्तःपरशूकलेशुकदशं पद्मदरकुण्डिकां दण्डं शक्तिमचिन्त्यधर्मजलजं घण्टां सुराभावितां प्रभां देवे शैर्वपर्जने मिहमहां लक्ष्मीं महालक्ष्म्याद्यावदेवताभ्यो नमः। आवाहनार्थे आसनार्थे अक्षरान् समर्पयामि। ॐ हिरण्यवर्णामरणीं सुवर्णनिगतप्रजां चन्द्रामृण्मयीं लक्ष्मीं जातवेदो मावः तां महावह जातवेदो लक्ष्मीं परमगामिनीं यस्यां हिरण्यं विद्ये जङ्गामष्टं पुरुषानः पद्मपूर्वामृतपद्यामसुरान् प्रबोधनीं श्रियं देवीमपौमये श्रीरमादेवी दशरां तां हिरण्यप्राणामासनाञ्चलन्ते सुञ्चान् सर्वयन्ते पद्मसुतां तस्य कर्तमेन प्रजा भूरामयि सर्वभगवत्तमा श्रियं वासय मे कुले मातरं पद्ममादने तापत्रजुन्तस्निग्धाने चक्रीतपदमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां यत्करणे यज्ञं सुरणां हेममादने सूक्तं पञ्चदशश्रेकावन्तुरवेद जातवेदसेचनभावसोमकाले ततः परशरतगाणविश्वानावे वसुन्धरदाग्निः तामग्निवसाश्वदाजुरन्तीं वैरोचने कर्मफले दृष्टां दुर्गां देवीं शरणमहं प्रपद्ये सदरसजरसे नमः। अग्ने त्वं वारयानव्यो अस्मान् स्वस्ति भरतु दुर्गाण विश्वाः ओष्टपृथ्वे बहुलानुर्वे भवादोकायनया यशयोः विश्वानन्दो दुर्गः जातवेदस्तिं सर्वदामाजलदानवर्षे अग्ने अद्रिमन्मृदागुणानो अस्माकं बोध्यविदाद्रोणाः प्रजनादिजगतः मानमग्रमग्निगहो वेम परमार्थदस्तात् ततः परशरतदुर्गाण विश्वाक्षामदेवो अजसरदाग्निः प्रत्नोषगमेण्योध्वरेषु जनाचहो दानव्यसत्रे स्वाञ्जाग्ने जनमं विप्रय स्वास्मभ्यजसोपगमाय वो वरजुष्टमयि जोनिशक्तन्तवे इन्द्रविष्णोरसञ्चरेम नागस्य पृष्ठमपि सम्मुदानो वैष्णवेन्द्रो हिमालयन्तां कात्यायनाय विद्महे कन्याकुमारि धीमहि प्रचोदयात्। देवस्तत्त्वाद् विरप्रथमेश्वनोर्बाहुभ्यां भूष्णोस्ताभ्यां यन्त्रेणाग्ने स्वासाम्राज्येनाभिषिञ्चामि बृहस्पते स्वासाम्राज्येनाभिषिञ्चामि बलाय श्रियेर्जन्नाद्याय ॐ पूर्वस्वः अमृताभिषेकोऽस्तु शान्तिः पुष्टिस्तुष्टिश्चास्तु। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतसृजां सुरां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां महावह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वं मृजानहम् अश्वपूर्वामृतपद्यामसनानप्रबोधनीं श्रियं देवीमपवये श्रीर्मा देवी दशरां कांसोस्मितां हिरण्यप्राकारामादरां तृप्तां द्रवयन्तीं पद्मेतरां पद्मवर्णां तामेव श्रियं चन्द्रतां प्रभासां युरदाजुरन्तीं श्रियं लोके देवदृष्टां तां मधुनेमीं शृणमहमृद्य लक्ष्मीर्मेण शरान्वावृणे आदित्यवर्णे तपसोदरादो वनस्पतिस्तववृक्षोद्बिल्वः तस्य फलानि वदानन्दमायान्दिरायादिमाया लक्ष्मीः उभयधमान् देवदगकीर्तिश्चमणनादः राजरभूतोद्वराट्रेऽस्मिन् कीर्तिमरुद्यन्द्रारमे पृथ्वीपादामदां ज्येष्ठां लक्ष्मीं नारयाम्यहम् अभूतमसमृद्यं च सर्वादरणमे गृहात् गन्धद्वारान्तरादर्शानित्यपुष्टाङ्गरेषिणीम् ईश्वरीक सर्वभूतानां तामिह भुवये श्रियां मनसः काममागोतिं माटसत्यमधीमहि शूनागुरुमोऽन्यस्य मयि श्रीरायतः कर्तमेन प्रजा भूता मयि सम्भवकर्तमा श्रियं वासुरे मे कुले मातरं पद्ममादने तापसर्जन्तस्निग्धाने चक्लीतवसमे गृहे निजदेवी मातरं श्रियं वासये मे कुले आर्दा यः करणे यष्टिं सुवर्णां हेममादने सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावः मृण्मयीं लक्ष्मीं जातवेदो मावः। लक्ष्मीमनपगामनें यस्यां हिरण्यं प्रभूरङ्गावोदास्योष्वां विन्दयं पुरुषारः यशुतिप्रयतो भूत्वा जुहुयाराजमन्वः सूक्तं 15 श्रीकामस्तुरञ्जवेद महालक्ष्मी विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। जातवेदसे नवाम सोममरारे यतो नरः वेदः विश्वानावेव सुन्दरदात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीङ्करमफले दृष्टां दुर्गां देवी शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्ति परति दुर्गाण विश्वाः पूष्णपृथ्वी बहुलानुर्वीपवातोकाजनया यशयोः विश्वानुनो दुर्गः रारवेदस्यन्दनावाजुरदानवर्षे अग्ने अत्रिमन्मनजागृणानो अस्माकं बोध्यविधातनोनां प्रजराजितगजहमानमुग्रमग्निगुहवेम परमातरस्तार पुनः परषट् दुर्गाण विश्वाक्षामद्देवो अजतरतात्यग्निः प्रत्नोषगमेड्योध्वरेषु सनाचो दानव्यटतस्सि स्वाञ्चा अग्ने तनवं विप्रय स्वास्मभ्यञ्जसोपगमाय स्वा गोभिर्जुष्टमय जोनिषिक्तन्तवे इन्द्रविष्णोरसञ्चरेम नागस्य पृष्ठमपि संवदानो वैष्णवेन् लोकैहमारेन्दां कात्यायनाय विद्महे कन्याकुमार धीमहि तन्नो दुर्गे प्रचोदयात्। अन्यमस्परिक्षतात इत्यानमो देवी निररुदैर्भवस्तु स्वाहा। ओम वाजोतकरिणा इवत् पवोषाणां रवारेकगृणव्रथाय रवारदा स्वाहा। ओम अभित्वा देव सुमतरीशानं वार्याणां तनावन् भागमीमहे स्वाहा। आदित्यानमग्रहदेवरा प्रियन्दा। अक्षस्त्रपरशु गदेषु कुलिशं पद्मन्दनकुण्डिकाम्।